ओम इदां पीतवस्त्रं गणपति देवतां। ओम ह्रीं त्रिलोकेशाय नमः। आत्मज्ञान ओम त्रिलोकेशाय नमः। आत्मा के बाद कनि कखनो ने कोनो रास्ताके दऽ दै जेतै। ओम योगविद्याय नमः। पूर्णं एतानि पुष्पाणि। ओम योगविद्याय नमः। ओम महाभागा हे सत्य तथा प्रिय शिवदर्शन शिवदर्शनक ज्योतिः असिताग्नि कृतास्तमा। ओम नमो देव सर्वे तथा शङ्कररूपिणे सफलानि ममाङ्गानि पूर्व हर्षतः एक पुष्पांजलि। ओम दुर्गवृक्षाय नमः। दुर्गवृक्षे ध्यान बोलते। ओम महाराजाच्या शंकासन पूर्ण रंग विभागनाम नाना रत्न समाकीर्णां कंकणैः पदकैरपि विराजमानां कविभिः बाहुभिः सुमनोहरैः सर्गं भूय शङ्काश विकासि सुपङ्कजं निर्मला धैर्य विश्व धैर्य योजनैः त्रिभिः।